जय श्री कृष्ण ओम श्री परमात्म नम श्रीमद्भगवद्गी अथ अध्यायः संजय उवाच तथा कृपया विष्ट वाक्यं उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वा कष्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यम् अस्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रम् हृदय दौर्बल्यन् त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथम् भीष्ममहं सङ्ख्ये द्रोणै च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन गुरून हत्वा हि महानुभावान् श्रेयो भोक्तुम् भैक्ष्यमपीहलोके हत्वार्थकामास्तु गुरूनि हैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मकतरन्नो गरीयो जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस् सेव स्थिताः प्रमुखे धार्तराष्ट्राः कर्पण्यदोषोपहतः स्वभावः पृच्छामि त्वाम् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितम् रूहि तन्मे शिष्यस्तेऽहं शाधि मान् त्वाम् न हि प्रपश्यामि ममापनुद्याद् अवाप्य भूमा वसपत्नरुद्धम् राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच

असोच्यान्वशोचस्व प्रज्ञावादाश्च भाषसे गतासू न गतासूश्च नानुशोच पंडिता नत्वेवाहै जातु नासन मे जनाधिपाः न चैव न सर्वे वयमत देहिनोस्मिन् यथा देहे कौमारं यौवनं तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेयशीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तां यं व्यथयन्त्येते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशितु तद्विद्धि येन सर्वमिदन्ततं विनाशमव्ययस्याश्च न कश्चित् कर्तुमर्हति अन्तवन्त इमे नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारञ्यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न ना हन्यते न जायते म्रियते वा कदाचिन् कदाचिन्नायम् भूत्वा भविता वा न भूयः अजो नित्य शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे വേദ വിനശിന് നിത്യം യജമവ്യയം കഥം സഹ് പുരുഷ പാർ കങ്ങ്ഹന്തിക്കം വാസാം ജീർണ യഥാ വിഹായ നവാനി ഗൃഹ ഗൃഹാതി നരോപരാണി തധാ ശരീരാണു വിഹാ ജീർണ സംയാതി നവാനി ദേഹി नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदाह्योऽयम् अक्लेद्योऽशोष्य एव च नित्यस्सर्वगतस्थाणोरचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वामन्यसे तथा पित्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवै जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवत् चैनमन्यशृणोति श्रुत्वा वेदन चैव कश्चित् देहे नित्यमवध्योयन् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धि युद्धा श्रेयोऽन्यक्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनक्षत्रियः पार्थ लभन्ते युद्धमिदृशम् अथ चेत्वमिमं चेम धर्म्यं संग्रामं करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापं अवाप्स्यसि अकीर्तिं च भूतानि कथयिष्यन्ति ते संभावितस्य च कीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मास्यन्ते त्वां महारथाः येषाञ्च त्वम् बहुमतो भूत्वा यास्य शिलाघवम् अवाच्यवादाश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यन् ततो दुःखतरन् किम् हतो व प्राप्स स्वर्ग जीवा भोक्ष्यसेंह तस्माुत्तिष कौंतेय युद्धाशय लाभा सृभालाभौ जया ततो तुद्धा युजस्व न पापम्वापस्यसी येशा ते भीता सांख्ये बुद्धिर्योगे त्विमाम श्रुणु बुद्ध्या युक्तो यया पार्थ कर्म प्रहास्यसि नेहा भिक्रमनाशोस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दना बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसा, व्य, बुद्धयो व्यवसायिनां यामि मां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरतः पार्थ नान्यदस्तीति वादिनः कामात्मान स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलाम् भोगैश्वर्यगतिम्प्र भोगैश्वर्यप्रसक्ता तयापहृत चेतसां व्यवसायात्मिका बुद्धिस्समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निद्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्यो समो भूत सोग उच्य से दूरण ह्यवर कर्म बुद्धिगानंजय बुद्ध शरणमच कृपणा फल हे तव बुद्धियुक्त जहाती उभे सुकृत दुष्कृते तस्मागा युज्यस्व योग कर्म सुकौशल कर्मज बुद्धियुक्ता ही फल त्यक्त मनीषिण जन्म बंध विर्मुक् ఃపద్యనామయం యే మోహకలి బుద్ధిర్వ్యతరిష్యతి తాసి నిర్వేదం శ్రోతవ్యుతృతివి ప్రతిపన్నా తేదా స్థాస్తి నిశ్చలా సమాధా బుద్ధిస్తగమవాప్స్ అర్జున ఉచ స్థిత ప్రజ్ఞాషా సమాధిస్థావ स्थित किं प्रभाषेत किसीत किं श्री भगवाच प्रजहाति यदा काम सर्वान् पार्थ मनोगता आत्मनेत्मुष्ट स्थित प्रज्ञस्तोच्य दुखेष्वनुद्विघ्न मना सुखेशु विगत स्पृह यसानिस्ने ताप्य शुभाशुभम नाभिनंद न्वेस्त तस् प्रज्ञा प्रतिष्ठिता यदा संहरते चयकूर्मो इंद्रियांद्रििया प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषश्च विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे ही यस्त्येन्द्रियाणि तस्च प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान पूँसस संगस्तेशु पजायते संगत संजायते काम कामात क्रोधो भिजायते क्रोधाद भवति समोहस सम्मोहा स्मृति विभ्रम बुद्धिनाशो बुद्धिनाशा प्रणश्यति राग द्वेष वियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसोह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च शान्तिर् अशान्तस्तः कुतः सुखम् इन्द्रियाणां हि चरताय यन्मनोऽनुविधीयते तदंश्य हरति प्रज्ञ वायुर्नावमिवांभसी तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इंद्रियाणि इंद्रियार्थेभ्य तस्य प्रज्ञा प्रतिष्ठिता यानि शा सर्वभूतानां तस्यां जागर्त जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायम् प्रविशन्ति सर्वे सशान्तिमाप्नोति न कामकामे विहाय कामान्यः सर्वान् पुमाश्चरति निःस्पृहः निर्ममो निरहङ्कारस् सशान्तिमधिगच्छति एषा ब्राह्मे स्थितिः पार्था नयनाम् प्राप्य विमुह्यति स्थिवाशमकाले ब्रह्म निर्वाण मृति ओं तत्सदी श्रीमद्भगवीता उपनिषत्सु ब्रह्म विद्यार्जुन संवाद सांख्य योगो नाम द्वितयोध्याय जय श्रीकृष्ण